अस्य श्रीचन्द्रकवचस्तोत्रमहामन्त्रस्य गौतमऋषिः अनुष्टुप्छन्दः सोमो देवता रं बीजं संशक्तिः ॐ कीलकं श्रीसोमग्रहप्रसादसिद्ध्यर्थे जपे विनियोगः ध्यानम् सोमं द्विभुज पद्मं च शुक्लाम्बरधरं शुभं श्वेतगन्धानुलेपं च मुक्ताभरणभूषणं श्वेतास्वरधमारूढं मेरुञ्चैव प्रदक्षिणं सोमं चतुर्भुजं देवं केयूरमकुटोज्ज्वलं वासुदेवस्य नयनं शङ्करस्य च भूषणम् एवं ध्यात्वा जपेन्निच्चं चन्द्रस्य कवचं मुदा अथ चन्द्रकवचम् शशी पातु शिरोदेसे फालम् पातु कलानिधिः चक्षुषी चन्द्रमा पातु श्रुतिपातु कलात्मकः घ्राणं पक्षकरः पातु मुखं कुमुदबान्धवः सोमः करौतु भे पातु स्कन्धौ पातु सुधात्मकः ऊरू मैत्रेनिधिः पातु मध्यं पातु निशाकरः कटिं सुधाकरः पातु पुरः पातु शशं धरः मृगाङ्को जानुणि पातु जङ्घे पात्व मृताब्धिजः पादौ हिमकरः पातु पातु चन्द्रोऽखिलं वपुः एतद्धि कवचं पुण्यम् भुक्तिभुक्तिप्रदायकं यः पटेच्छ्रुण्याद्वापि सर्वत्र विजीद् भवेत् इति श्रीब्रह्मवैवर्तमहापुराणे दक्षिणखण्डे श्रीचन्द्रकवचम्